इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः परमानन्द झा। प्रथमं मुख्य वार्ताः। केन्द्र प्रशासनं कोविड मसूरणेन जनस्वास्थ्येन च सम्बद्धान् विषयान् अधिकृत्य गतदिवसे राज्यैः केन्द्रशासित प्रदेशैश्च सह समीक्षोपवेशनं विहितवत्। प्रशासनेन कोविड संक्रमितेषु बालेषु रेमडेसिविर औषधस्य प्रयोगः पूर्णतया प्रतिबन्धितः। देशे कोविड संक्रमणात् स्वस्थीभूतानां जनानां प्रतिशतता प्रवर्ध्य सम्प्रति 94.77 परिमिता संजाता। अपि च प्रधानमन्त्री श्रीनरेन्द्रमोदी श्वः परश्वश्चेति दिवसद्वये सप्तदेश समूहस्य आन्तर्जालिके शिखर सम्मेलने भागं ग्रहीष्यति। प्रियाः श्रोतारः, समस्तेऽपि देशे पुनः प्रवर्धमानेन कोरोना संक्रमणेन जनाः नितरां भयाकुलाः दृश्यन्ते। भवन्तः प्रार्थ्यन्ते यत् कोविड मसूरणम् अवश्यं स्वीकुर्वन्तु, असावधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखावरणं धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं क्षालयन्तु, औषधम् अपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। केन्द्र प्रशासनं कोविड मसूरणेन जनस्वास्थ्येन च सम्बद्धान् विषयान् अधिकृत्य गतदिवसे राज्यैः केन्द्रशासित प्रदेशैश्च सह समीक्षोपवेशनं विहितवत्। उपवेशने तेन राज्य प्रशासनानि आगृहीतानि यत् तैः स्वास्थ्य कार्मिकाणाम् अग्रिम पंक्तिक कार्यकर्तॄणां च कृते कोविड मसूरणस्य द्वितीय मात्रा प्रदानम् अभिलक्ष्य विशिष्य ध्यानमाधेयम्। अस्य उच्चस्तरीयोपवेशनस्य अध्यक्षतां केन्द्रीय स्वास्थ्य सचिवः राजेश भूषणः अकरोत्। मन्त्रणोपवेशने राष्ट्रिय कोविड मसूरण कार्यक्रमम् अधिकृत्य प्रसारितानां संशोधित दिङ्निर्देशानां प्रवर्तन विषये विस्तरेण समीक्षा संजाता। प्रशासनेन कोविड संक्रमितेषु बालेषु रेमडेसिविर औषधस्य प्रयोगः पूर्णतया प्रतिबन्धितोऽस्ति। सहैव पञ्चवर्षतः न्यूनवयस्कानां बालानां कृते मुखावरण धारणम् अपि अनावश्यकं घोषितम्। एतच्च परामर्श जातम् केन्द्रद्वारा सद्यः प्रसारितेषु दिङ्निर्देशेषु समाविष्टं विद्यते। अत्रेदं ज्ञातव्यम् अस्ति यत् केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रालयस्य स्वास्थ्य सेवा महानिदेशालयेन 18 न्यूनवयस्कानां बालानां कृते कोविड रोग प्रबन्धन विषये एका समग्रा दिङ्निर्देशिका प्रकाशितास्ति। निर्देशेषु एतदपि प्रोक्तम् यत् क्षुद्र लक्षण युतानां बालानां कृते प्रयोगशाला परीक्षणानि परिवर्जनीयानि, केवलं मध्यम गंभीर प्रकरणेषु एव उक्त परीक्षणानि विधेयानि। देशे कोविड संक्रमणात् स्वस्थीभूतानां जनानां प्रतिशतता प्रवर्ध्य सम्प्रति 94.77 परिमिता संजातास्ति। स्वास्थ्य मन्त्रालयः विज्ञापितवान् यत् विगते अहोरात्रे कोविड संक्रमणस्य 94,000 नूतन प्रकरणानि प्रकाशमायातानि, 151,000 च जनाः स्वस्थतां गताः। देशे इदानीं कोविड महामार्या संकलय्य 11,67,000 च जनाः संक्रमिताः। प्रधानमन्त्री श्रीनरेन्द्रमोदी श्वः परश्वश्चेति दिवसद्वये सप्तदेश समूहस्य आन्तर्जालिके शिखर सम्मेलने भागं ग्रहीष्यति। विदेश मन्त्रालयस्य प्रवक्ता अरिन्दम बागची गतदिवसे नवदिल्ल्यां वार्ताहर सम्मेलने असूचयत् यत् सम्प्रति ब्रिटेनम् अस्य सप्तदेश समूहस्य अध्यक्षतां विदधाति। एतद्वर्षे सम्मेलने भारतं दक्षिण कोरिया दक्षिणाफ्रीका चेति राष्ट्रत्रयम् अतिथिरूपेण आमन्त्रितं विद्यते।